हरि ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 14. दिनम्। अस्तु, एतावत्पर्यन्तं वयम् अर्जुनस्य वादं श्रुतवन्तः। प्रायशः 29तमश्लोकादारभ्य, तस्मात् पूर्वमेव 28तमश्लोके एव तस्य वादः आरब्धः। दृष्ट्वेमं स्वजनं कृष्ण इत्यस्मात्। ततः 40तमश्लोकपर्यन्तं सः सर्वं वदति। ततः परं तत्र सञ्जयस्य श्लोकः कश्चन भवति, तेन तत्र प्रथमाध्यायस्य समापनं भवति। तत्र 47तमश्लोकः। सञ्जय उवाच एवं उक्त्वा अर्जुनसङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः। अत्र पदच्छेदः। एवं उक्त्वा अर्जुनः सङ्ख्ये रथोपस्थे उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः। अत्र एवम् उक्त्वा अर्जुनः सङ्ख्ये रथोपस्थे उपाविशत्। अत्र रथोपस्थ उपाविशत्, तत्र रथोपस्थे इत्यत्र अयादेशः भवति। पुनः यकारस्य वैकल्पिकलोपत्वात् तत्र रथोपस्थ उपाविशत् इति भवति। अयादेशे कृते यकारस्य विकल्पेन लोपः तत्र भवितुमर्हति। अत्र विकल्पलोपः कृतः यकारस्य, अतः रथोपस्थ उपाविशत् इति रूपम्। पुनः विसृज्य सशरं तत्र मकारस्य अनुस्वारः, पुनः चापं तत्रापि अनुस्वारः, पुनः शोकसंविघ्नमानसः। अत्र पदपरिचयं पश्यामश्चेत् सङ्ख्ये इत्युक्ते युद्धक्षेत्रे इत्यर्थः। पुनः रथोपस्थे इत्यत्र एतत् रथस्थाने अथवा रथे, रथस्य उपरि इत्येव अर्थः। तत्र रथे इति अर्थः, वस्तुतः रथस्य उपरि। पुनः उपाविशत्, उपविशति इत्यस्य लङ्लकाररूपं भूतकाले उपाविशत् इति। पुनः सशरं चापं, तत्र चापः इति धनुः भवति, तस्य विशेषणं सशरम्। अत्र शरेण यद् तद् सशरम्। अत्र सशरः चापः, अतः द्वितीयया तत्र सशरं चापम्। So chapam, which is there along with the sharas. पुनः शोक संविघ्न मानसः। अत्र मानसः, मानसं नाम मनः। मनःशब्दात् स्वार्थे अनिकृते मानसशब्दः। अत्र मानसशब्दस्य अपि अर्थः मनः इत्येव। मनः चेतः इति अर्थः भवति मानसम्। अत्र पुनः शोकसंविघ्नमानसः इत्यत्र पश्यामश्चेत् तत्र शोकेन संविघ्नम् इति शोकसंविघ्नम्। पुनः बहुव्रीहौ अत्र शोकसंविघ्नं मानसं यस्य सः इति शोकसंविघ्नमानसः। One who has mind which is affected by the shoka. अत्र वस्तुतः शोक शब्देन न शोकः एव परिगण्यते, तत्र मोहः अपि तत्र परिगण्यते इति ज्ञेयम्। वस्तुतः कमेण्ट्रीस् व्याख्यायां द्रष्टुं शक्नुवन्ति। अत्र शोकमोहादिभिः संविघ्नं मनः अथवा मानसं यस्य सः शोकसंविघ्नमानसः। इदानीम् अन्वयं पश्यामश्चेत् अत्र उपाविशत् इति क्रियापदम्, उपविष्टवान् इति अर्थः। अत्र कः उपविष्टवान्? अत्र अर्जुनः उपविष्टवान्। अर्जुनः कीदृशः अस्ति तदानीं? शोकसंविघ्नमानसः अस्ति अर्जुनः। He is affected by shoka and moha. Such a Arjuna
sat down. So shokam samvigna manasah Arjunah upavishat. Kutra rathopasthe, rathasthane ratasya upari upavishtavan. पुनः अत्र किं कृत्वा उपविष्टवान्? सशरं चापं विसृज्य उपविष्टवान्. अत्र चापं धनुः त्यक्त्वा सः उपविष्टवान्. पुनः धनुः केवलं धनुः एव, तत्र धनुषा सह तत्र शरान् अपि त्यक्तवान् इति तत्र अर्थः. सशरं चापं त्यक्त्वा रथे उपविष्टवान्. अत्र उपवेशनात् पूर्वम् अथवा चापत्यागात् पूर्वं सः किं कृतवान्? संख्ये एवम् उक्तवान्. अत्र एवं नाम पूर्वम् एतद् उक्तं 19 श्लोकादारभ्य इति मन्ये. 19 श्लोकादारभ्य पूर्वतनश्लोकपर्यन्तम् एतद् उक्तं तत्सर्वम् उक्त्वा एवम् उक्त्वा सः अर्जुनः संख्ये एवम् उक्त्वा अत्र रणक्षेत्रे युद्धक्षेत्रे एवम् उक्त्वा शोकसंविघ्नमानसः अर्जुनः सशरं चापं विसृज्य त्यक्त्वा रथोपस्थे रथस्योपरि उपविष्टवान् इति तत्र अन्वयः तथा अर्थः अपि. अस्तु, अत्र अयं श्लोकः सञ्जयेन उच्यते. एतत्तु सञ्जयेन उच्यते. एतावत्पर्यन्तं पूर्वं यद्यद् उक्तं तत्सर्वं साक्षात् अर्जुनेन एव उक्तम्. अत्र विशेषः कः इत्युक्ते अस्मिन्नेव अध्याये अर्जुनेन एतावन्तः श्लोकाः उक्ताः. इत्युक्ते अर्जुनस्य वादार्थम् एतावन्तः श्लोकाः सन्ति. इतः परं वस्तुतः अर्जुनस्य तावन्तः श्लोकाः न भवन्ति. मध्ये मध्ये केचन एव श्लोकाः अग्रे भविष्यन्ति. ततः परम् अग्रे अधिकतया कृष्णस्य एव वादः भवति. ततः परम् अत्र सञ्जयस्य श्लोकः अन्ते भवति. एवम् उक्त्वा अर्जुनः उपविष्टवान् इति सः सञ्जयः समापयति अत्र. Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.